नैयायिकानां व्यापारः धात्वर्थः, परन्तु कृतिः प्रत्यर्थः। फलव्यापारो धात्वर्थो, परन्तु अस्माभिः व्यापारे अन्तर्भावितस्य यत्नस्य धात्वर्थत्वं तेन अङ्गीकुर्वन्ति, अपि तु प्रत्यर्थत्वम् अङ्गीकुर्वन्ति। एवञ्च प्रत्ययस्य कः अर्थः? तिङर्थस्य तिङर्थः कर्ता इति न अङ्गीक्रियते, तिङर्थः कृतिः। इदानीं कर्ता कथं लभ्यते इति चेत् प्रथमान्तपदं संसर्गेण सम्बध्यते तर्हि प्रथमान्तार्थे अन्वयः। इतराविशेषणीभूतप्रथमान्तार्थे आख्यातार्थ कृतेः अन्वयः अस्ति। एवञ्च पाकानुकूलकृतिमान् इति अर्थः आगच्छति पचति इत्यस्य। पचति इत्यस्य वस्तुतः पाकानुकूलकृतिः पचति इत्यस्य अर्थः। चैत्रः पचति इति प्रयोगे सति चैत्रः इति प्रथमान्तस्य समव्यवहारः समीपे उच्चारणमस्ति इति कारणेन पाकानुकूलकृतिमां चैत्र इति बोधः। तत्र आख्यातार्थः संख्या अस्ति तेषामपि। संख्यायाः कुत्र अन्वयः? संख्यायाः आख्यातार्थसंख्यायाः प्रथमान्तार्थे एव अन्वयः। एवञ्च आख्यातार्थसंख्याप्रकारकबोधे प्रथमान्तपदजन्योपस्थितिर्हेतुरिति कार्यकारणभावः वाच्यः नैयायिकादीनां। सोऽपि चन्द्र इव मुखं दृश्यते, देवदत्तो भुक्त्वा व्रजति इत्यादौ चन्द्रत्वार्थयोः आख्यातार्थ अन्वयात् इतर अविशेषणत्वघटितः इति अतिगौरवम्। चन्द्र इव मुखं दृश्यते, चन्द्र इव मुखं दृश्यते इत्यत्र दृश्यते इति आख्यातस्य अर्थः संख्या कुत्र अन्वयति? मुखम् इति प्रथमान्ते अन्वयति। प्रथमान्तार्थे मुखम् इति प्रथमान्तस्य यः अर्थः अस्ति तस्मिन् अन्वयति। चन्द्र इव इत्यस्ति, तत्र अन्वयः मास्तु, संख्यायाः मुखम् इत्यत्र अन्वयः अस्तु। अतः तत्र किं वक्तव्यम्? आख्यातार्थसंख्याप्रकारकबोधं प्रति इतराविशेषणीभूतप्रथमान्तार्थोपस्थितिः कारणमिति वक्तव्यम्। यतः चन्द्रः इति प्रथमान्तमस्ति, परन्तु चन्द्रः इति प्रथमान्तस्य मुखार्थे विशेषणत्वेन अन्वयः। तद्वत् देवदत्तो भुक्त्वा व्रजति, तत्र देवदत्तः इति प्रथमान्तं, भुक्त्वा इति क्त्वान्तं प्रथमान्तं, व्रजति इत्यत्र तिङर्थः। एवञ्च तिङर्थः कृतिः अस्ति, तद्वत् संख्या अपि अस्ति। एवञ्च संख्यायाः कुत्र अन्वयः? देवदत्ते एव अन्वयः उचितः। भुक्त्वा इति प्रथमान्तार्थे अन्वयः न उचितः। अतः तत्रापि इतराविशेषणत्वघटितकार्यकारणभावः वक्तव्यः। आख्यातार्थ संख्यान्वय आख्यातार्थसंख्याप्रकारक शाब्दबुद्धित्वावच्छिन्नं प्रति
ഇതരാവിശേഷണീഭൂത പ്രഥമാന്താർത്ഥ ഉപസ്ഥിതിः കാരണം. एवञ्च इतराविशेषणत्वघटितः प्रथमान्तार्थः इति योजनीयम्. एवम् इतराविशेषणीभूत इति अधिकतया योजनीयं कारणभावे इति अतिगौरवमस्ति. एवं तादृशगौरवं मा भूत्. इदमपि कर्तृकर्मणोराख्यातार्थत्वे मानमिति स्पष्टं भूषणे. आख्यातार्थः कर्ता कर्म इति स्वीकारे एतादृश गौरवमति नैयायिकमते गौरवमति कार्यकारणभावे गौरवमपि प्रमाणं भवति इति वैयाकरणभूषणे स्पष्टं कृतमस्ति. अनन्तरं भूषणसारे कालस्य विशेषणत्वे उच्यते. कालस्तु व्यापारे विशेषणं तथा हि वर्तमाने लड् इत्यत्र अधिकारात् धातोरिति लब्धं. तच्च धात्वर्थं वदत् प्राधान्यात् व्यापारमेव ग्राहयतीति तत्रैव तदन्वयः. व्यापारस्य विशेषणं भवति कालः. आख्यातार्थः कालः अस्ति. पचति इत्यत्र ति इति प्रत्ययस्य वर्तमानकालः अपि अर्थः अस्ति. तस्य कुत्र अन्वयः? वर्तमाने लट् इति अधिकारः अस्ति. एवञ्च तत्र वर्तमाने लट् इत्यत्र सूत्रे अधिकारसूत्रं धातोरिति अस्ति. एवञ्च धातोरिति अधिकारात् धातोः वर्तमाने. धातोः इत्यस्य कः अर्थः? एवञ्च धातुशब्दप्रयोगः अर्थप्रतिपादनाय. धातोरर्थः. एवञ्च वर्तमाने धातोः अर्थे धातोः लट् भवति. धातोः इत्यत्र पञ्चम्यन्तम्. एवञ्च धातोः परं प्रत्ययः लट् भवति. कस्मिन् अन्वयः अस्ति लडर्थस्य? लडर्थस्य अन्वयः तत्र धातोः इति उक्तत्वात् धातोः अर्थे अन्वेति. धातोः अर्थः फलं व्यापारश्च. तत्र प्रधानं किमस्ति? प्रधानं व्यापारः. एवञ्च धातोरिति लब्धं तच्च धात्वर्थं वदत्. तद् पदं धात्वर्थं वदति. एवञ्च धात्वर्थं वदत् तत्पदं प्राधान्यात् व्यापारमेव ग्राहयति. एवञ्च व्यापारबोधकं पदं भवति धातोः इति. एवञ्च तत्रैव धात्वर्थभूते व्यापारे एव तदन्वयः कालान्वयः. कालस्य अन्वयः धात्वर्थभूते व्यापारे. वर्तमाने लट् इत्यादि सूत्रेषु धातोः इति अधिकारात् तत्र धात्वर्थे अन्वयः भवति. तत्रापि धात्वर्थद्वयमस्ति. फलं व्यापारश्च. तत्र फलव्यापारयोः व्यापारस्यैव प्राधान्यात् व्यापारे धात्वर्थः कालः अन्वेति. न च संख्यावत् कर्तृकर्मणोः एव अन्वयः शङ्क्यः. अतीतभावनाके कर्तरि पचतीत्यापत्तेः अपाक्षीदित्यनापत्तेश्च संख्यायाः कर्तृप्रत्ययसमव्याहारे कर्तरि अन्वयः उक्तः. पचति इत्यत्र एकत्वविशिष्ट कर्ता अर्थः उक्तः. तद्वत्
कालः कुत्र अन्वेति पचति इत्यत्र वर्तमानकालः एवञ्च वर्तमानकालः कुत्र अन्वेति समानप्रत्योपात्तत्वात् कर्तरि अन्वेति इति वक्तुं न शक्यते यद्यपि संख्या समानप्रत्योपात्तत्वात् कर्तरि अन्वेति तत्र तथापि कालः तत्र न अन्वेति किं कारणम् अतीतभावना के कर्तरि पचति इत्यापत्तेः व्यापारः यदा नास्ति परन्तु कर्ता अस्ति तदानीं कथं प्रयोगः देवदत्तः पचति इति प्रयोगः उचितो वा देवदत्तः किञ्चित् कालात् पूर्वं पाकं कृत्वा इदानीम् अन्यत् किमपि करोति इदानीं न पचति इदानीं तस्य पाकव्यापारः नास्ति एवञ्च तस्य भावना अतीतभावना कः कर्ता भवति इदानीं देवदत्तः तर्हि देवदत्तः पचति इति प्रयोगः भवति वा नैव किं कारणं यस्मिन् अवसरे पाकव्यापारः प्रचलति तस्मिन् अवसरे एव देवदत्तः पचति इति प्रयोगः उचितः कर्ता पाकव्यापारस्य कर्ता इदानीम् अस्ति इति कृत्वा देवदत्तः पचति इति प्रयोगः न उचितः तत्र उचितं किम् अपाक्षीत् लुङ् उचितं लुङ् प्रयोगः उचितः अपाक्षीदिति न प्रयोगः स्यात् यदि अतीतभावना के कर्तरि अपि अर्थात् कर्तरि कालस्य अन्वये तर्हि यदि कर्ता वर्तमानकालाविच्छिन्नः कर्ता इदानीमपि अस्ति तर्हि तत्र पचति इत्येव आपत्तिः अपाक्षीदित्यनापत्तेः उचितः प्रयोगः लुङः अपाक्षीदित्यस्य अपाक्षीत् चैत्रः अपाक्षीत् देवदत्तः अपाक्षीत् पुनः पाक अनारम्भदशायां कर्तृसत्त्वे पक्ष्यतीत्यनापत्तेश्च कश्चन अस्ति सः पाकं करिष्यति वयं जानीमः परन्तु कर्ता भाविकाले भविष्यतः पाकव्यापारस्य कर्ता इदानीम् अस्ति यदि तिङ्प्रत्ययस्य अर्थः कालः कर्तरि अन्वये तर्हि चैत्रः पश्चात्काले पाकं करिष्यति तर्ह्यपि पाकं पक्ष्यति इति प्रयोगः नैव भविष्यति पचति इति प्रयोगः स्यात् वस्तुतः इष्टः प्रयोगः कः चैत्रः पक्ष्यति अर्थात् भाविकाले एवञ्च पाकं करिष्यति पाकव्यापारस्य कर्ता भवति तथापि सः इदानीमपि अस्ति एवञ्च तस्य वर्तमानकालत्वम् अस्ति इति कृत्वा न अतः तिङ्प्रत्ययस्य अर्थः कालः कर्तरि न अन्वेति पुनः कर्मणि अपि न अन्वेति पच्यते ओदनः पच्यते तण्डुलः तादृशप्रयोगेषु पच्यते इति ते प्रत्ययस्य कर्म अर्थः ते इति प्रत्ययस्य अर्थः कालः कुत्र अन्वेति कर्मणि न अन्वेति पुनः काले अन्वेति यदि पाकव्यापारः भवति तर्हि पच्यते इति प्रयोगः परन्तु पाकव्यापारः इदानीं न भवति पश्चात्काले भविष्यति तर्हि पाककर्ता भाविकाले यः पाकं करिष्यति सः चैत्रः इदानीम् अस्ति इति कारणेन चैत्रः पचति इति प्रयोगः न उचितः
चैत्रः पक्ष्यति इत्येव प्रयोगः उचितः। अतः कर्मणि अपि प्रत्ययार्थः तिङर्थः कालः न अन्वयति। एवं कर्तरि न अन्वयति, कर्मणि न अन्वयति। एवं तर्हि कुत्र अन्वयः इति इदानीं चिन्तनीयं। नापि फले तदन्वयः। फलमस्ति धात्वर्थः, तत्र अन्वयति वा न वा? तत्र तिङर्थः कालः न अन्वयति। किं कारणं? फलानुत्पत्तिदशायां व्यापारसत्त्वे पचतीत्यनापत्तेः पक्ष्यतीत्यापत्तेश्च इत्यवधेयम्। फलं नोत्पद्यते। यदि कश्चन पचति, पाकं करोति, तस्य यत्नः अस्ति, सः सर्वं स्वीकृत्य पाकस्य या सामग्री अपेक्षिता सा सामग्री तेन स्वीक्रियते। तदनन्तरं पाकव्यापारः तेन आरब्धः। एवमपि फलं न उत्पद्यते। फल अनुत्पत्तिदशायां कीदृशः प्रयोगः इष्टः? फले अन्वये तर्हि फलरूपः ओदनः न निष्पद्यते इति कारणेन पचति इति प्रयोगः न भविष्यति। व्यापारे अन्वयः अस्ति इति कारणेन इदानीं चैत्रः पाकयत्नं करोति, पाकव्यापारं करोति, परन्तु फलं न भवति। अतः व्यापारः अस्ति इति कारणेन फलं नास्ति चेदपि पचति इति प्रयोगः। अन्यथा फले अन्वयः तर्हि तत्र व्यापारसत्त्वे फलासत्त्वे चैत्रः पक्ष्यति इति प्रयोगापत्तिः। एवम् अस्माकम् अनुभवबलमपि स्वीकर्तव्यं सर्वत्र। पुनः फलम् अस्ति, व्यापारः सर्वत्र धातोः अर्थः अस्ति वा न वा? एतद्विषयेपि प्रतिपादनमस्ति। अस्ति इति प्रयोगः। पुनः भवति इति प्रयोगः, विद्यते इति प्रयोगः। तत्र व्यापारः प्रतीयते वा? अस्ति इत्यत्र सत्ता फलरूपेण अस्ति, परन्तु तत्र सत्तानुकूलव्यापारः कः? तस्य अवयवचालनं नास्ति इति चिन्तयन्तु। अत एव तत्र अत्र उच्यते न च आमवादजडीकृतकलेबरस्य उत्थानानुकूलयत्नसत्त्वादुत्तिष्ठति प्रयोगापत्तिः परयत्नस्य अज्ञानात् अप्रयोगात्। इदानीम् उत्तिष्ठति इति प्रयोगः करणीयः तर्हि तत्र यत्नः अस्ति तर्हि उत्तिष्ठति इति प्रयोगः भवति। परन्तु कश्चन आमवातेन जडीकृतः जडः अस्ति, अवयवानां चलनं नास्ति, परन्तु सः उत्थानार्थं यत्नं करोति। एवं तर्हि तः उत्तिष्ठति इति प्रयोगः भवति वा न वा? व्यापारः अस्ति, परन्तु प्रयोगः न दृश्यते। कस्मात्? परयत्नस्य अज्ञानात् अप्रयोगः। परयत्नस्य तस्य आत्मनिष्ठव्यापारः अस्ति। यः जीवात्मना वर्तते, परन्तु जीवात्मना प्रेरिताः अवयवाः न प्रवर्तन्ते, तर्हि कथं ज्ञातुं शक्यते सः उत्थानार्थं यत्नं करोति इति? एवञ्च तस्य यत्नस्य अज्ञानं भवति अस्माकम्। अतः उत्तिष्ठति इति तस्य विषये प्रयोगः नास्ति। कारणं तस्य यत्नः अस्माभिः न ज्ञायते, अतः तादृशप्रयोगः नास्ति। पुनः किञ्चित् चेष्टादिना अवगतौ अयम् उत्तिष्ठति। पुनः फलं कस्मात् न जायते? उत्थानरूपं फलं कस्मात् न जायते? शक्त्यभावात् फलं तु न जायते इति लोकप्रतीतेः इष्टत्वात्।
लोकप्रतीतिः अस्ति, जनानां प्रतीतिरस्ति। किं यदि कश्चित् तत्र तिष्ठति समीपे, सः जानाति किम् अयम् उत्थानार्थं यत्नं करोति। कथं जानाति? जानाति यतः तस्य हस्तस्य वा पादस्य वा ईषत् चलनं यत्र कुत्रापि दृश्यते। तदानीं सः जानाति एषः उत्थातुं यत्नं करोति। तदानीम् अयम् उत्तिष्ठति इति प्रयोगः भवति। अयम् उत्तिष्ठति। परन्तु कस्मात् सः उत्थितः न तिष्ठति? कारणं शक्तिः नास्ति। शक्त्यभावात् फलं तु न जायते, फलं तु न जायते शक्त्यभावात् इति ज्ञानमस्ति। अतः तत्र उत्तिष्ठति इत्यत्रापि तत्रापि व्यापारः अस्ति। व्यापारस्य सत्त्वे सति व्यापारे कालस्य अन्वयात् वर्तमानकालप्रयोगः। अनन्तरं वैयाकरणभूषणसारे मूले उच्यते एवं तिङर्थाः विशेषणमेव। तिङर्थो विशेषणं। तिङर्थाः सन्ति कर्तृकर्मसङ्ख्याकालाः। एवञ्च कर्ताविशेषणं भवति धात्वर्थव्यापारे, कर्मविशेषणं भवति धात्वर्थफले, पुनः कालः विशेषणं भवति धात्वर्थव्यापारे, संख्याविशेषणं भवति तिङर्थे कर्तरि कर्तृप्रत्ययसंव्याहारे, तिङर्थे कर्मणि कर्मप्रत्ययसंव्याहारे। भावनैव प्रधानं, प्रधानं भावनैव। यद्यपि प्रकृतिप्रत्ययार्थयोः प्रत्यार्थस्यैव प्राधान्यम् अन्यत्र दृष्टं, तथापि भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तात् भूवादिसूत्रस्थक्रियाप्राधान्यबोधः भाष्याच्च धात्वर्थभावनाप्राधान्यमेव अध्यवसीयते। इदानीं भावनैव प्रधानम् इत्युच्यते। वैयाकरणाः धात्वर्थव्यापारमुख्यविशेषकशाब्दबोधम् अङ्गीकुर्वन्ति। मीमांसकाः अपि भावनामुख्यविशेषकशाब्दबोधम् अङ्गीकुर्वन्ति। तत्र भावना आख्यातार्थः तिङर्थः इति मीमांसकानां मतं। व्यापारः धात्वर्थः इति अस्माकं वैयाकरणानां मतम्। इदानीं प्राधान्यं भावनायाः इति साधयितुं मीमांसकाः किं वदन्ति? प्रकृतिप्रत्ययो सहार्थं भूतस्तयोः प्रत्ययार्थः प्रधानं। प्रकृतिप्रत्ययो इदानीं धातुः तिङ्, प्रकृतिप्रत्ययो सः संयुज्य अर्थं ब्रूतः, अर्थं वदतः। एवञ्च धातोः अर्थः अस्ति, धातुः वदति। प्रत्ययस्य तिङ् प्रत्ययस्य अर्थः अस्ति, तिङ् प्रत्ययः वदति। एवञ्च तयोः परस्परं योगः अपि यथा सम्भवम् अस्ति। पुनः तत्र कस्य प्राधान्यं? तत्र प्राधान्यं प्रत्ययार्थस्य इति मीमांसकानां न्यायः। प्रकृतिप्रत्ययो सहार्थं ब्रूतः तयोः प्रत्ययार्थः प्रधानं। तादृशन्यायम् अङ्गीकृत्य वदन्ति अत्र आख्यातार्थः भावना इति। वयमपि अङ्गीकुर्मः, परन्तु तिङन्तस्थलेन, तिङन्तस्थले एवं प्रत्यार्थः प्रधानमिति वयं न अङ्गीकुर्मः। किं कारणं? तथापि एवम् अन्यत्र दृष्टं, प्रत्यार्थस्य प्राधान्यम् अन्यत्र दृष्टं, परन्तु अत्र न। भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तात्। निरुक्ते किम् उक्तमस्ति? निरुक्ते उक्तं भावप्रधानम् आख्यातम्। आख्यातं नाम तत्र तिङन्तं।
तिङन्ते भावः प्रधानं पुनः सत्त्वप्रधानानि नामानि सत्त्वप्रधानानि नामानि नामसु सुबन्तपदेषु सत्त्वस्य द्रव्यस्य प्राधान्यम् इति निरुक्तमस्ति। एवञ्च यत्र यत्र नामपदं दृश्यते तत्र नामपदे विद्यमानस्य द्रव्यार्थस्य प्राधान्यमस्ति। तत्र प्रकृत्यर्थस्य प्राधान्यं तत्र अस्ति। तद्वत् तिङन्ते तत्र तिङन्तस्य प्रकृतिभूतस्य धातोः अर्थः व्यापारः तर्हि तत्र भावप्रधानम् आख्यातं भावः प्रधानम्। एवं वैयाकरणानां मते तिङन्ते धातुः अस्ति, धातोः अर्थः व्यापारः, तस्य प्राधान्यं वयं स्वीकुर्मः। एवञ्च प्रत्यार्थस्य प्राधान्यं स्वीकुर्मः इति नास्ति, भावप्रधानम् आख्यातम् इत्येव निरुक्तकारेण उक्तम्। आख्यातं तिङन्तं भवति इति वयं वदामः। एवञ्च आख्याते व्यापारस्य प्राधान्यं। मीमांसकाः तत्र आख्यातमिति तिङेव इति स्वीक्रियते तर्हि तेषां तिङर्थः भावना प्रधानं भवति। परन्तु भाष्ये सात्वर्थभावना प्राधान्यम् उच्यते। भूवादिसूत्रस्थ क्रियाप्राधान्यबोधकभाष्यमस्ति। भूवादयो धातवः इत्यत्र वा इत्यस्य किमर्थं प्रयोगः? वा इति क्रियाबोधनाय एवञ्च भू आदि गणस्य बोधकः शब्दः वा इति प्रकारार्थे भवति। एवञ्च क्रियाबोधकत्वेन प्रकारत्वं तत्र। एवञ्च वासदृश्याः वा प्रकाराः क्रियाबोधकाः। एवञ्च क्रियाबोधकाः भ्वादेः धातुसंज्ञाः इत्यादि भाष्यकारप्रतिपादनमस्ति। तत्रैव तात्वर्थभावनायाः प्राधान्यं क्रियायाः प्राधान्यं प्रतिपादितमस्ति इति भावनायाः प्राधान्यं मीमांसकैः भावनायाः प्राधान्यं वाक्ये उच्यते। अस्माभिः वैयाकरणैरपि व्यापारस्य भावना अपरनामधेयस्य व्यापारस्य व्यापारो भावना सैवोत्पादना सैव च क्रिया इत्यादि वक्ष्यते। एवञ्च तस्य व्यापारस्य एव प्राधान्यमस्ति इत्युक्तम्। अपि च आख्यातार्थप्राधान्ये तस्य देवदत्तादिभिः समम् अभेदान्वयात् प्रथमान्तस्य प्राधान्यापत्तिः तथा च पश्यमृगो तावतीत्यत्र भाष्यसिद्धैकवाक्यता न स्यात्। प्रथमान्तमृगस्य धावनक्रियाविशेष्यस्य दृशिक्रियायां कर्मत्वापत्तौ द्वितीयापत्तेः न चैवम् अप्रथमासामानाधिकरण्यात् शत्रुप्रसङ्गः। एवमपि द्वितीयायाः दुर्वारत्वेन पश्यमृग इत्यादि वाक्यस्यैव असम्भवापत्तेः। न च पश्येत्यत्र तमिति कर्म अध्याहार्यं वाक्यभेदप्रसङ्गात्। उत्कटधावनक्रियाविशेषस्यैव दर्शनकर्मतया अन्वेष्य प्रतिपिपादयिषितत्वात् अध्याहारे अनन्वयापत्तेश्च। मूलम् एव अत्र पठितं भूषणसारस्य। आख्यातार्थप्राधान्ये यदि आख्यातार्थस्य प्राधान्यं भवेत् तर्हि आख्यातार्थस्य देवदत्तादिभिः समम् अभेदान्वयात् प्रथमान्तस्य प्राधान्यापत्तिः। नैयायिकानाम् एवं भवति। तत्र
आख्यातार्थः अर्थात् तिङ्प्रत्ययार्थः कृतिः भवति। एवञ्च कृतेः तत्र संसर्गमर्यादया आकाङ्क्षादिभिः किं भवति प्रथमान्तार्थे अन्वयः। एवञ्च कृत्याश्रयः इत्यर्थः स्वीक्रियते। विक्लित्यनुकूल कृत्याश्रयः विक्लित्यनुकूल व्यापार आश्रय कृत्याश्रयः व्यापारजनक कृत्याश्रयः। एवञ्च तस्य प्रथमान्तार्थे चैत्र इत्यादौ अन्वयः। एवं किं भविष्यति इत्युक्ते प्रथमान्तस्य प्राधान्यम् आपद्येत। प्रथमान्तस्य प्राधान्यम्। एवञ्च प्रथमान्तस्य प्राधान्ये को वा दोषः? नैयायिकानां मतम् अङ्गीकृतमित्येव वयं वदामः। एवं न, अस्माकम् आचार्यः पतञ्जलिः महाभाष्यकारः परमप्रामाणिकः, तस्य वचनस्य लङ्घनं न स्यात्। कथं? पश्यमृगो धावति एकं वाक्यं, भाष्यसिद्धा एकवाक्यता पश्यमृगो धावति इत्यत्र अस्ति। प्रथमान्तमृगस्य धावनक्रिया विशेष्यस्य दृशिक्रियायां कर्मत्वापत्तौ द्वितीयापत्तेः। यदि पश्यमृगो धावति, पश्य इति एकं तिङन्तं, मृगो धावति इति अपरं तिङन्तम्। एवञ्च उत्कटगमनं धावनम्, उत्कटचलनम्, अत्यन्तं वेगेन चलनं धावनं भवति। एवञ्च तादृशधावनक्रियायाः कर्ता भवति वस्तुतः मृगः। अस्माकं मते धावति इति तिङ् अस्ति, तिङर्थः कर्ता अस्ति। एवञ्च उत्कटगमन अनुकूल व्यापारः तत्र अस्ति। पुनः व्यापारः कस्य अर्थः? धातोः अर्थः। तिङ्प्रत्ययस्य अर्थः कर्ता अस्ति। एवञ्च एककर्तृकः उत्कटधावन व्यापारः अस्ति। एवञ्च धावति इत्यनेन वर्तमानकालिकः व्यापारः वयं जानीमः। तत्र मृगः इति प्रथमान्तं पदम्, एवञ्च मृगः इति प्रथमान्तेन उपस्थापिते अर्थे धावन कर्तुः प्रत्ययार्थस्य अन्वयः। तत्र प्राधान्यं कस्य अस्ति इत्युक्ते तत्रापि धावनक्रियायाः प्राधान्यम्। एवं पश्यमृगो धावति इति यः वदति तस्य आशयः कः? मृगः अतिशीघ्रं धावति, उत्कटधावनं भवति, तस्य धावनं पश्य इत्येव अर्थः। परं अस्माकं मते एवं भवति। एवञ्च पश्य इत्यत्र त्वत्कर्तृकः व्यापारः अस्ति। त्वत्कर्तृक प्रेरणाविषयीभूतः दर्शनव्यापारः। त्वं पश्य, त्वं किं पश्य? मृगो धावति। एवञ्च मृगकर्तृकं शीघ्रं धावनं पश्य इत्येव आशयः। एवं एतस्य वाक्यस्य एकत्वम् एकवाक्यत्वं स्वीकृतं भाष्यकारेण।
परन्तु नैयायिकमतं स्वीक्रिये तर्हि पश्यमृगो धावति इत्यत्र मृग एव तत्र प्रथमान्तार्थ एव तत्र प्रधानं भवति तर्हि पश्य इत्यस्य कर्म किं भवति? मृगः भवति। एवं तर्हि दृशिक्रियायाः कर्मत्वम् आपद्यते इति कृत्वा द्वितीयापत्तिः। एवं पश्य मृगो धावति इति कथयितुं न शक्यते। मृगः इत्यस्य स्थाने द्वितीयान्तस्य प्रयोगः मृगमित्यस्य प्रयोगः आवश्यकः। न चैवम् अप्रथमासामानाधिकरण्यात् शत्रुप्रसङ्गः। एवमपि द्वितीयायाः दुर्वारत्वेन पश्यमृग इत्यादि वाक्यस्यैव असम्भवावत्तेः। एवं सति इदानीं प्रथमासामानाधिकरण्यम् अत्र द्वितीया भवति तर्हि मृगमिति द्वितीया भवति तर्हि इदानीम् अप्रथमासामानाधिकरण्यम् अस्ति धावति इत्यस्य तर्हि किं भवति? लटः शतृशान च अप्रथमासमानाधिकरणे इति सूत्रेण तत्र लटः स्थाने शत्रुप्रत्ययस्य अपि प्रसङ्गः। एवं शत्रुप्रत्ययः भवति तर्हि तत्र तावत् शब्दः प्रयोक्तव्यः। तावत् प्रत्ययः प्रयोक्तव्यः तर्हि तावन्तं मृगम् इत्यनेन मृग इत्यत्र मृगस्य एवञ्च दर्शनक्रियायां कर्मत्वं भवति इति कारणेन तत्र द्वितीया स्यात्। द्वितीयान्तेन सामानाधिकरण्यात् धावति इति प्रयोगः नैव स्यात्, धावन्तम् इति स्यात्। एवं तर्हि पश्यमृगो धावति इति वाक्यस्य असम्भवः। तत्स्थाने किं प्रयोक्तव्यं? तत्स्थाने वक्तव्यं पश्यमृगं धावन्तम्। एवञ्च भाष्यकारेण उक्तं वाक्यम् असाधु स्यात्। एवं तर्हि वाक्यस्य साधुत्वम् अन्यथा कर्तुं शक्यते इति वदामश्चेत् उचितं वा? न च पश्येत्यत्र तमिति कर्म अध्याहार्यं वाक्यभेदप्रसङ्गात्। पश्य इति क्रियापदमस्ति। धावति इति क्रियापदं मृगः इत्यनेन अन्वयति। पश्यति इति क्रियापदम् अपि कुत्र अन्वयति इति चिन्ता अस्ति। मृगशब्दे प्रथमान्तेन अन्वयति। एवञ्च पश्यति इत्यस्य अर्थभूतदर्शनं मृग इति प्रथमान्तार्थेन न अन्वयति इति कृत्वा तत्र द्वितीया तर्हि धावति इति न उचितं, तत्र शत्रनं प्रयोक्तव्यम्। एवं तर्हि पश्यमृगो धावति इति प्रयोगः स्यात् तर्हि मास्तु एकवाक्यता। तत्र तम् इति अध्याहारं कुर्मः। धावति मृगः तं पश्य। धावति मृगः तं पश्य इति तम् इति अध्याहारः कर्तुं शक्यते। एवं तर्हि वाक्यस्य दोषः न भवति। पश्य इत्यस्ति, धावति मृगः। पश्य तं कं मृगः धावति तम्। एवं तर्हि को वा दोषः? वाक्यभेदः। एकं वाक्यं न। भाष्यकारमते एकं वाक्यं भवति, परन्तु यदि तम् इत्यध्याहृत्य साधुत्वं वदामः तर्हि तत्र वाक्यद्वयं स्यात्, न तु एकं वाक्यं। पुनः अर्थेपि दोषः।
यः वदति पश्य मृगो धावति इति तस्य तात्पर्यं कुत्र अस्ति? कस्य अर्थस्य विवक्षा? मृगः धावति इत्यस्य मृगदर्शने नास्ति, मृगस्य उत्कटधावने तात्पर्यं। मृगस्य तादृश उत्कटं धावनं द्रष्टव्यं त्वया इत्येव आशयः। एवं प्रतिपादयिषा कस्य अर्थस्य? प्रतिपिपादयिषा मृगस्य धावनं दर्शयितुं। त्वं पश्य मृगस्य उत्कटं धावनम्। एवं तर्हि पश्य तम् इति वयं वदामः तर्हि मृगः धावति सत्यं, तं पश्य। एवञ्च कस्य प्राधान्यं भविष्यति? तस्य धावनस्य प्राधान्यं न भविष्यति इति। एवञ्च अध्याहारेपि अन्वयः न भवति। एवञ्च प्रतिपिपादयिषितः अर्थः न लिप्येत इत्येव आशयः। एवञ्च भावनाप्रकारकबोधे प्रथमान्तपदजन्योपस्थितिः कारणमिति नैयायिकोक्तं नादरणीयम्। नैयायिकाः भावनाप्रकारकबोधे प्रथमान्तपदो जन्योपस्थितिः कारणमिति वदन्ति। नैयायिकानां मतं स्वीकर्तुं न शक्यते। भाष्यकार एव परमप्रधानं। भाष्यकारस्य वचनलङ्घनं, पुनः तत्र अनुभवविरोधः, प्रतिपादयितुम् इष्टः अर्थः न वाक्येन लिप्यते। पश्यमृगो धावति इत्यत्र। अतः नैयायिकैः उच्यते भावनारूपः अर्थः प्रकारः। अतः भावनाप्रकारकबोधे शब्दबोधे विशेष्यत्वेन प्रथमान्तपदजन्योपस्थितिः कारणम् इति नैयायिकानां कार्यकारणभावः। सः कार्यकारणभावः अङ्गीकर्तुं न शक्यते। अस्माकं मते तु यथार्थव्यापारमुख्यविशेषकः शाब्दबोधः। तादृशशाब्दबोधे स्वीकृते दोषो नास्ति। नैयायिकानां वा मीमांसकानां वा मतं स्वीकर्तुं न शक्यते। तत्र मीमांसकमते अपि दोषः उक्तः, नैयायिकमतेपि दोषः उक्तः।